योगज्ञानम् योगनिद्रावशं गतं विचेतनं विभुं विष्णुं तत्रास्तां चक्रिरेसुरान् स्थितेषु सर्वदेवेषु निद्रासुप्ते जगत्पदे चिन्तामाभूसुमा सर्वे ब्रह्ममुद्रपुरोगम तानुवाजा तदा शक्र किं कर्तव्यासुरोत्तमाम् निद्राभङ्गं कथं काम्या चिन्तयन्तो सुरोत्तमाम् ममुवाजा तदा शम्भुर्निद्राभङ्गे अस्ते दूषणं कार्यं चैव प्रकर्तव्यं यज्ञस्यासुरसत्तम उत्पादिता तदा वाग्म्रीं ब्रह्मणा परमेष्टिना तया पक्षयितुं तत्र धनुषो अग्रं धरास्थितं पश्यति अग्रे तदा निम्नं गमिष्यति शरासनं तदा निद्रा विमुक्तो असौ देवदेवो भविष्यति देवकार्यं तदा सर्वं भविष्यति न संशया सा वम्रीं सन्ति देशादा देवदेव सनातनम् तमुवाच तदा वम्रे देवदेवस्य मामदे निद्राभङ्गम् कथं कार्यो देवस्य जगतां गुरो निद्राभङ्गः कदाचिदोदं पत्यो प्रीतिवेदनं शिशु मातृविभेदच्च ब्रह्मेर्गत्या समं स्मृतम् तत्कथं देवदेवस्य करोमि सुगनाक्षरं किं फलं वक्षणादेवाय्यन चापं करोम्यहम्